नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। गुरुपूर्णिमा दिवसे संस्कृत शौर्यम् इति फेस्बुक गणमाध्यमेन मया सांख्ययोगदर्शनपरम्परा इति विषयमधिकृत्य व्याख्यानं प्रदातुमिष्यते। सांख्ययोगदर्शनयोः अध्ययनम् अध्यापनं वा यथा इतरशास्त्रेषु अध्ययनम् अध्यापनं वा भवति, तया रीत्या क्वचिदेव संस्थासु क्वचिदेव स्थानेषु गुरुकुलेषु वा अस्य अध्ययनं प्रचलति। किन्तु कस्मिंश्चित् काले सांख्यदर्शनमेव सदृशं दर्शनान्तरं नास्ति इति स्थितिरासीत्। अत्यन्तं प्राचीनं दर्शनं भवति सांख्यदर्शनं। वयम् एवम् इतिहासे शृणुमः। तत्र बौद्धदर्शनस्य यः प्रवर्तकः बुद्धः, सोऽपि सांख्यदर्शनस्य सिद्धान्तान् जानाति स्म। तत्र अरुच्य अन्यत्र गतवान् सः अन्यो विषयः, किन्तु सांख्यदर्शनस्य कपिलमुनेः उपदेशस्य च प्रभावः बुद्धस्य उपरि अपि आसीत् इति ज्ञायते। अनन्तरं यदा वयम् उपनिषत्सु पश्यामः, उपनिषत्सु नैकत्र सांख्ययोगशब्दयोः उल्लेखः दृश्यते। भगवद्गीतायां दृश्यते। ब्रह्मसूत्रकारः अस्मिन् काले वेदान्तदर्शनमेव दर्शनीयतमं दर्शनम् इति कीर्तिम् अवाप्नोति। तत्र वेदान्तदर्शने शारीरकमीमांसाशास्त्रं ब्रह्मसूत्र अपरं, तस्मिन् दर्शने भगवान् सूत्रकारः बादरायणः स्वसिद्धान्तस्थापनेन सह बहूनि अन्यानि दर्शनानि निराकरोति। स्वपक्षस्थापनादौ तेन अनन्तरं परपक्षनिराकरणं कृतं। परपक्षनिराकरणावसरे किं दर्शनं सः प्राधान्येन निराकरोति इति विचार्यमाणे तेन निराकृतं प्रमुखं दर्शनं। निराकृतेषु दर्शनेषु प्राथम्यं प्राप्नोति सांख्यदर्शनं। तत्र किं कारणमिति अस्माभिः विचारणीयम्। यतः अस्मिन् काले तु सांख्यदर्शनस्य निराकरणीयता नापेक्षते, किन्तु सूत्रकारः तत्र अधिकं ध्यानं दत्त्वा सांख्यदर्शनं निराकरोति। किं तत्र कारणम् इति विचार्यमाणे तत्र समन्वयाध्याये अन्तिमम् एकं सूत्रम्, एतेन सर्वे व्याख्याता इति। तस्य कोऽर्थः, सांख्यमतस्य निराकरणेन इतरमतान्यपि निराकृतानि भवन्ति। भाष्यकारः लिखन्ति, प्रधानमल्लनिबर्हणन्यायेन अतिदिशति। वेदान्तिना निराकर्तव्येषु दर्शनेषु प्रधानं स्थानं प्राप्नोति सांख्यदर्शनं। तस्मिन् काले तदेव मुख्यं दर्शनं, प्रसिद्धं दर्शनम् आसीत्। समन्वयाध्याये एव वयं पश्यामः, अधिकरणम् आरभ्यते। शारीरकमीमांसाशास्त्रे प्रथमे अध्याये उपनिषद्वाक्यानां विचारः कर्तव्यः, किन्तु तत् आरभमाणः सूत्रकारः सांख्यमतं निराकृत्य गच्छति ईक्षत्यधिकरणे। अनन्तरं द्वितीयाध्याये तु सांख्यमत निराकरणम् अस्त्येव, मध्येपि क्वचित् सांख्यमतनिराकरणं दृश्यते। तेन वयम् ऊहितुं शक्नुमः यत् सांख्यदर्शनं कस्मिंश्चित् काले मुख्यं स्थानम् अवाप्नोत्। उपनिषत्सु
यद्यपि साङ्ख्ययोगशब्दयोः उल्लेखः दृश्यते तत्कारणं साङ्ख्ययोगाभिपन्नम् इति वर्तते। एवं योगशब्दं स्वीकुर्मश्चेत् तत्रैव कठोपनिषदि अन्ते तां योगमिति मन्यन्ते स्थिरामिन्द्रियधारणाम् इति वर्तते। एवं श्वेताश्वतरोपनिषदि साङ्ख्ययोगसिद्धान्तानाम् उल्लेखः दृश्यते। किन्तु किं कापिलं साङ्ख्यं मतम् एव उपनिषत्सु स्वीकृतं तस्यैव उल्लेखः कृतः इति कश्चन प्रश्नः भवति। किन्तु शङ्करभगवत्पादैः इदं स्फुटं प्रतिपादितं यत् साङ्ख्ययोगशब्दाभ्याम् उपनिषदि कापिलं साङ्ख्यमतं न स्वीकृतं। यतः तत्र यद्यपि कपिलस्य माहात्म्यं संकीर्त्यते, अग्रे एकं वाक्यं विचार्यमाणं वर्तते, ऋषिं प्रसूतं कपिलं यस्तमग्रे इति वाक्यमस्ति श्वेताश्वतरोपनिषदि। साङ्ख्यमतं नाम किं भवति इत्युक्तौ उपनिषत्सु वैदिकं साङ्ख्यमतम् उपदिष्टं। किं नाम तद् वैदिकं भवति? वेदप्रतिपाद्यं। साङ्ख्यशब्देन, साङ्ख्यशब्दस्य अर्थं यदा वयं विचारयामः सम्यक् ख्यायते, प्रकाश्यते वस्तुतत्त्वम् अनया इति संख्या, तत्त्वज्ञानमित्यर्थः। तत् प्रतिपादकं शास्त्रं किन्तु साङ्ख्यस्य अर्थः भवति तत्त्वज्ञानं। ये तत्त्वज्ञानिनः ते साङ्ख्याः। एवञ्च साङ्ख्याः इत्युक्तौ ज्ञानिनः, तत्त्वज्ञानिनः, संख्यावन्तः। तर्हि साङ्ख्यदर्शने एव अयमर्थः गच्छति खलु इति चेत्, यद्यपि कपिलमहर्षिणा प्रणीते दर्शने साङ्ख्यदर्शनम् इति नाम वर्तते, तथापि तत्रैव अस्य सीमा नास्ति। यथा गीतायामपि बहुत्र साङ्ख्ययोगशब्दयोः उल्लेखः वर्तते। तत्रापि अस्माभिः ज्ञातव्यं कपिलमहर्षिप्रणीतं साङ्ख्यदर्शनं तत्र न प्रतिपाद्यते। कुतः? तत्र साङ्ख्ययोगदर्शनयोः बहुत्र साम्यात्। केचन एवं वदन्ति अनयोः ऐक्यं वर्तते सिद्धान्तदृष्ट्या, अतः उभयमपि इदम् एकमेव। स्वयं भगवानाः तत्र साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः, एकमप्यास्ति तत्सम्यक् उभयोर्विन्दते फलं, यत् साङ्ख्यैः प्राप्यते स्थानम् इत्यादि श्लोकाः सन्ति। किन्तु तस्मिन् श्लोके इदं साङ्ख्यदर्शनं वा योगदर्शनं वा न अभिप्रेतम्। तत्र तु साङ्ख्यं नाम ज्ञानं, योगः तदुपायः, विशिष्य कर्मयोगः इत्यस्मिन् अर्थे योगशब्दः गीतायां प्रयुज्यते। एवञ्च तत्त्वज्ञानं तदुपायभूतः योगः, एतदुभयम् एकमेव। कुतः? योगस्यापि फलं तदेव। यत् साङ्ख्यस्य ज्ञानस्य फलं तदेव योगस्यापि फलम्। अतः फलैक्यात् अनयोः भेदो नास्ति इति तत्र उक्तं। तत्र कपिलमहर्षिप्रणीतं साङ्ख्यदर्शनं मा अभिप्रेतम्। अनन्तरं कपिलमहर्षि इति कोऽयं? साङ्ख्यदर्शनस्य प्रवर्तकः कपिलः इति तु प्रसिद्धमेव। कपिलः अयं कः? इतिहासपुराणेषु बहुत्र कपिलनाम्ना अनेके पुरुषाः उल्लिखिताः सन्ति। ते सर्वे समानाः इति वक्तुं न शक्यते। विशिष्य पुराणेषु यथा भागवतपुराणे तत्र कर्दमदेवहूत्योः दम्पत्योः पुत्रः भगवान् विष्णुः तयोः दम्पत्योः पुत्रत्वेन अवततार इति निरूपितमस्ति। स्वमातरं प्रति सः साङ्ख्यतत्त्वानि उपदिशति इति निरूपणं तत्र वर्तते। अन्यत्र पुराणेषु अपि अस्ति। तर्हि अयमेव कपिलः किं साङ्ख्यदर्शनस्य प्रवर्तकः इत्युक्तौ न। कुतः? यतः पुराणेषु यः कपिलः वर्णितः तेन उक्तं तु दर्शनं सेश्वरं साङ्ख्यदर्शनं। पुराणेष्वपि साङ्ख्यमतस्य निरूपणं दृश्यते, किन्तु तत्र निरीश्वरसाङ्ख्यमतस्य निरूपणं नास्ति। पुराणेषु वर्ण्यमानं साङ्ख्यदर्शनं तु सेश्वरं। साङ्ख्यदर्शनानुसारं तु तत्र प्रकृतिः कर्त्री, तत्र सिद्धान्तविषये आधिक्येन न प्रविशामि, प्रकृतिरेव सर्वं करोति। तर्हि पुरुषस्य किं कार्यं? पुरुषस्तु पुष्करपलाशं निर्लेपः,
कथं प्रकृतिः सृष्ट्यादिकार्ये प्रवर्तते इत्युक्तौ स्वयमेव प्रवर्तते, केनापि केनापि न कार्यते प्रकृतिः, स्वयमेव पुरुषस्य भोगापवर्गार्थं प्रधानं प्रवर्तते। किन्तु पुराणेषु यदा वयं पश्यामः तत्र परमात्मा एव प्रधानं सृष्ट्यादिक्रियासु उन्मुखं करोति। तेन सः परमात्मा प्रधानं क्षोभयामास, अनन्तरं तत्तद्गुणानुसारं प्रधानस्य परिणामाः जाताः इति तत्र वर्णनमस्ति। किन्तु कपिलमहर्षिणा प्रणीतं यत् साङ्ख्यदर्शनं तत्तु निरीश्वरम्। अत एव वयं साङ्ख्यदर्शने ईश्वरस्य निरूपणं कुत्रापि न पश्यामः। कुतः? प्रकृतिरेव सर्वं करोति, ईश्वरस्य तत्र किं कार्यं? तत्र इतोपि एकः ग्रन्थः वर्तते साङ्ख्यसूत्रमिति। साङ्ख्यसूत्रग्रन्थे ईश्वरस्य निराकरणमेव कृतं। यद्यपि प्रसिद्धायां साङ्ख्यकारिकायाम् ईश्वरनिराकरण विषयः नागतः, किन्तु साङ्ख्यसूत्रग्रन्थे ईश्वरासिद्धेः इत्येव उक्तम्। ईश्वरस्य निराकरणं कृतं। केचन तु एवं वदन्ति, न साङ्ख्याः अपि तेपि सेश्वराः एव, ईश्वरासिद्धेः इत्यादि सूत्राणाम् अन्यो अर्थः विद्यते। ईश्वरः साधयितुमशक्यः इत्यर्थः, न तु ईश्वरो नास्ति इति। अतः साङ्ख्यमतं न निरीश्वरं। किन्तु तत्र तेषां भयं भवति यत् निरीश्वरमित्युक्तौ नास्तिकमतम् इति वा, अथवा आर्षवैदिकसाहित्यस्य विरोधः तेन कृतो भवति इति वा। किन्तु वस्तुतः साङ्ख्यदर्शनं निरीश्वरदर्शनं। साङ्ख्यकारिकां वयं यदा पश्यामः कुत्रापि ईश्वरस्य निरूपणं नास्ति। तत्त्वकौमुदी इति प्रसिद्धं व्याख्यानं वर्तते, ईश्वरस्य निरूपणं नास्ति। एवम् अन्यासु व्याख्यासु अन्येषु वा प्रसिद्धेषु ग्रन्थेषु। सर्वदर्शनसङ्ग्रहे विद्यारण्यमुनयः तत्र इतोपि वाचा एव ते खण्डयन्ति, ईश्वरः नास्ति। कुतो नास्ति? ईश्वरः किं करोति? यदि अस्ति, ईश्वरस्य कृत्यं किम् इति वक्तव्यं। किं करोति ईश्वरः? प्रधानमेव सर्वं करोति। अतः तैरुच्यते, यस्तु ईश्वरः करुणया प्रवर्तकः इति ईश्वरास्तित्ववादिनां वादः स गर्भस्रावं गतः इति वदन्ति। अतः साङ्ख्यदर्शनं तु निरीश्वरदर्शनं। निरीश्वरदर्शनं नाम नास्तिकदर्शनमिति तु न मन्तव्यं। कुतः? तस्य कार्यं किमित्युक्तौ प्रकृतेरेव सर्वकर्तृत्वप्रतिष्ठापनेन पुरुषस्य असङ्गत्वनिरूपणम्। योगदर्शने ईश्वरः प्रतिपादितः, सः अन्यः विषयः। तत्र तु क्लेशकर्मविपाकाशयैः अपरामृष्टः पुरुषविशेष ईश्वरः इत्युच्यते। एवं तत्र ईश्वरप्रणिधानाद्वा इति समाध्यनुग्राहकतया ईश्वरः वर्ण्यते। योगशास्त्रं तु सेश्वरं, तत्र विवादो नास्ति। किन्तु साङ्ख्यदर्शनं न तथा। कपिलमहर्षिणा प्रणीतं साङ्ख्यदर्शनं निरीश्वरदर्शनम्। अतः भगवदवतारभूतेन कपिलेन उपदिष्टम् इदं दर्शनं भवितुं नार्हति। तर्हि अन्यः कपिलः भवेत्। सः कः? ब्रह्मसूत्रग्रन्थे द्वितीयाध्याये स्मृत्यधिकरणमिति वर्तते। तत्र साङ्ख्यमतस्य निराकरणावसरे भाष्यकाराः वदन्ति, ऋषिं प्रसूतं कपिलं यस्तमग्रे ज्ञानेर्विभर्ति जायमानं च पश्येत् इति वाक्यमस्ति श्वेताश्वतरोपनिषदि। इदं वाक्यं स्वसिद्धान्ततया अर्थात् स्वसिद्धान्तस्थापनाय प्रमाणतया साङ्ख्यैः उद्ध्रियते। एवञ्च यस्य कपिलस्य माहात्म्यम् उपनिषत्स्वेव संकीर्तितं तेन प्रणीतं कापिलं दर्शनं साङ्ख्यदर्शनम् अप्रमाणं भवितुं नार्हति इति साङ्ख्यमतं। तथा साङ्ख्या अभिप्रयन्ति। किन्तु भगवत्पादाः शङ्कराचार्याः वदन्ति, तत्र कपिल इति नाम तु वर्तते इति तु सत्यं, किन्तु अयं कपिलः साङ्ख्यदर्शनस्य प्रवर्तकः भवितुं नार्हति। कुतो नार्हति? यतः स्वयं तर्केण स्वसिद्धान्तं स्थापयन् कपिलः वेदविरुद्धं मतं यदा वदति, तस्य कपिलस्य नाम्नः उल्लेखः उपनिषदा कथं क्रियेत? कपिल इति नाममात्रं वर्तते। तर्हि यः कोऽपि कपिलः भवितुमर्हति। यथा पुराणे इतिहासेषु रामायणे वा अन्यत्र वा तत्र सकरस्य पुत्राः अश्वस्य अन्वेषणे प्रवृत्ताः,
ते तथा अन्वेषणे प्रवृत्ताः कपिलमहर्षेः आश्रमं गताः। स एव अश्वस्य चोरः इति मत्वा तं मारयितुं यदा प्रवृत्ताः तदा तस्य नेत्रोद्घाटनेन ते सर्वे सगरस्य पुत्राः भस्मीभूताः इति कथा वर्तते। सोऽपि कपिलः, वासुदेवः इति तस्य अपरं नाम। एवञ्च अयमपि कपिलः श्वेताश्वतरोपनिषदि स्वीकृतः स्यात्। अतः साङ्ख्यमतं प्रमाणम् इति वक्तुम् इदं वाक्यं न उदाहर्तव्यमिति भगवत्पादाः वदन्ति। तत्र भगवत्पादानां निराकरणेपि कारणमन्यदस्ति। स्वसिद्धान्तस्थापनम् इति तु अस्ति, किन्तु किमर्थं स एव सिद्धान्तरूपेण स्वीकर्तव्यः? वेदान्तार्थ एव कुतः सिद्धान्तः इति विचार्यमाणे तत्र दर्शनेषु द्वैविध्यं वयं पश्यामः। एकस्मिन् स्थाने तर्कः प्रमाणतया स्वीक्रियते, अन्यस्मिन् पार्श्वे श्रुतिवाक्यं। यदा आस्तिकदर्शनानि वयं गणयामः तत्र साङ्ख्यं, योगः, एवमेव न्यायवैशेषिकाख्यं दर्शनद्वयं, पूर्वमीमांसा उत्तरमीमांसा। तत्र इतरेषु चतुर्षु आदिमेषु दर्शनेषु अथवा नास्तिकदर्शनेषु अपि तथैव तत्र श्रुतेः प्राधान्यं नास्ति। श्रुतिः न प्रमाणमिति न, श्रुतिः आस्तिकदर्शनरीत्या श्रुतिः प्रमाणमेव, किन्तु श्रुतिप्रमाणमेव आश्रित्य नैयायिका वा वैशेषिका वा योगाः अथवा साङ्ख्याः एते सिद्धान्तं न स्थापयन्ति। कथं तर्हि सिद्धान्तं स्थापयन्ति इत्युक्तौ तर्केण, अनुमानेन स्वीयम् अर्थं स्थापयन्ति, साधयन्ति। अनन्तरम् अनुमानेन सिद्धम् अर्थं श्रुतिः स्मृतिर्वा वदति, यदस्माभिः अनुमानेन साध्यते तस्यैव अनुवादं कुर्वन्ति श्रुतयः अथवा स्मृतयः इति ते वदन्ति। अतः स्वसिद्धान्तं संस्थाप्यते पश्चात् किञ्चित् श्रुतिवाक्यमपि उदाहरन्ति, एतावता श्रुतिमेव आश्रित्य सिद्धान्तं न स्थापयन्ति ते। यत्र स्वसिद्धान्तानुगुण्येन वाक्यं वर्तते तद्वाक्यं ते स्वीकुर्वन्ति। अतः एते साङ्ख्या वा योगा वा अथवा नैयायिकवैशेषिकादयः एते सर्वे तार्किकाः इत्युच्यन्ते। तर्कः तेषां मुख्यं प्रमाणम्। अतः तार्किकैः स्थापितः अयमर्थः। अपरत्र श्रुतिर्वर्तते, यदि श्रुतिविरुद्धः भवति अयमर्थः, तर्केण साधितः अर्थः यदि श्रुतिविरुद्धो भवति तर्हि सः न स्वीकर्तव्यः इति शङ्करभगवत्पादानां सिद्धान्तः। यदि श्रुत्यविरुद्धः तर्हि स्वीकुर्मः। अत एव एतेन योगः प्रत्युक्तः इत्यस्मिन् अधिकरणे भाष्यकारैः विचारितं किमर्थम् एवं क्रियते, साङ्ख्ययोगयोः निराकरणं क्रियते इत्युक्तौ यदि साङ्ख्ययोगदर्शनयोरपि श्रुत्यविरुद्धं तत्त्वं किञ्चित् वर्तते तद्वयं स्वीकुर्मः। श्रुतिविरुद्धमेव निराक्रियते, न तु श्रुतिसम्मतम्। अतः साङ्ख्यमतं वा योगमतं वा शङ्करभगवत्पादैः निराकृतम् इत्युक्तौ सर्वात्मना अप्रमाणमिति न, ये वेदविरुद्धाः अर्थाः तेषामेव अंशानां निराकरणं कृतम् इति अस्माभिः ज्ञातव्यम्। अतः साङ्ख्यदर्शनं कपिलमः, किन्तु तदीयः भगवदवतारभूतेन कपिलेन प्रवर्तितमिति तु न मन्तव्यम्। तर्हि कोऽयं कपिलः इति तु तथा निश्चेतुं न शक्यते। कश्चन आसीत् इत्येतावदेव वक्तुं शक्यते, यतः पुराणेतिहासेषु बहूनां कपिलानां नामसङ्कीर्तनात्। तर्हि कपिलमहर्षिणा प्रणीतः ग्रन्थः कः? केचन वदन्ति साङ्ख्यसूत्रमिति कश्चन ग्रन्थः इदानीम् उपलभ्यते। षडध्यायी, साङ्ख्यषडध्यायी इत्यपि तस्य नामान्तरम्। अयमेव ग्रन्थः महर्षिणा कपिलेन प्रणीतः इति वदन्ति, किन्तु वस्तुगत्या इदं न कपिलप्रणीतम्। कुतः? यः कोऽपि ग्रन्थः सः प्राचीनो वा आधुनिको वा कस्मिन् काले विरचितः इति ज्ञातुम् एकः उपायः वर्तते, तदीया भाषा। साङ्ख्यसूत्राणि यदा पश्यामः तत्र प्रतिपादितान् अर्थानपि यदा पश्यामः तेन वयं ज्ञातुं शक्नुमः यत् अयं ग्रन्थः न प्राचीनकाले विरचितः। कपिलस्तु अत्यन्तं प्राचीनः, तेन कपिलेन अयं ग्रन्थः रचितो भवितुं नार्हति। तत्र तु साङ्ख्यसूत्रग्रन्थे
मतान्तरनिराकरणम् अद्वैतदर्शनस्यापि निराकरणं कृतम्। तत्र शङ्करभगवत्पादैः अन्यैश्च ये सिद्धान्ताः औपनिषदाः प्रतिष्ठापिताः तेषामपि निराकरणं कृतं। नाद्य तत्र एवं ते निरूपणं कुर्वन्ति, पुरुषाः बहवः सन्ति, पुरुषाः बहवश्चे आत्मैकत्वप्रतिपादकानां श्रुतिवाक्यानां विरोधः इति शङ्काम् उद्भाव्य न तथा नाद्वैतश्रुतिविरोधो जातिपरत्वात् इति वदन्ति। अर्थात् अद्वैतश्रुतिविरोधो नास्ति। कुतो नास्ति? यतः तत्र आत्मा अद्वितीयः एकः इत्युक्तौ आत्मा एकः इत्यभिप्रायो न, आत्मत्वजातिरेका। आत्मत्वजातिः एका, आत्मानस्तु बहवः। अतः श्रुतिविरोधः साङ्ख्यमते नास्ति इति ते वदन्ति। एवञ्च एतादृशनिराकरणरीतिमपि वयं दृष्ट्वा ज्ञातुं शक्नुमः। अत्र तु कपिलेन, इदं तु कपिलेन प्रणीतं भवितुं नार्हति। तर्हि अप्रमाणं वा इति चेत् अप्रमाणम् इति तु न, तत् प्रमाणमेव। अनेकेषु ग्रन्थेषु साङ्ख्यसूत्राणि अपि उद्ध्रियन्ते, किन्तु तेन आदिविदुषा परमर्षिणा कपिलेन प्रणीतम् इदं भवितुं नार्हति। एवञ्च कपिलस्य उपदेशेन इदम् आरब्धम् इति तु निश्चेतुं शक्नुमः। अग्रे कथं परम्परा प्रवर्तिता इत्युक्तौ तत्र इदानीम् उपलभ्यमानग्रन्थेषु मूर्धन्यस्थानं भजते साङ्ख्यकारिका। तामेव आश्रित्य यदा विचारयामः तत्र ग्रन्थान्ते ग्रन्थकारः वदति, एतत् पवित्रमग्र्यं मुनिरनुकम्पया आसुरये प्रददौ, आसुररपि पञ्चशिखाय, तेन च कृतं बहुधा तन्त्रम् इति वदति। प्रथमतः महर्षिणा कपिलेन समारब्धमिदं, तेन आसुरये, कपिलस्य प्रथमः शिष्यः भवति आसुरिः। क्वचित् व्याख्यानेषु कथापि वर्ण्यते, सः आसुरिः आदौ गृहस्थधर्मे रतः आसीत्। अयं तस्य समीपं गत्वा पृच्छति, किं भोः आसुरे, किं गृहस्थधर्मे रमसे? तदा सः अङ्गीकरोति, आम् अहं रमे इति। एवं वर्षसहस्रानन्तरं पुनः पृच्छति, तदानीमपि रमे इति वदति। पुनः वर्षसहस्रानन्तरम् आगत्य पृच्छति कपिलः, तदा आसुरिः वदति, न रमे भोः। अनन्तरं तस्य अधिकारलक्षणं ज्ञात्वा आसुरिं साङ्ख्यतत्त्वानि उपदिशति कपिलः इति निरूपणं वर्तते। एवञ्च आसुरिः कपिलस्य प्रथमः शिष्यः। तत्र अनेकेषां शिष्याणाम् उल्लेखः ग्रन्थान्तरेषु दृश्यते। एवं तत्र व्यासभाष्ये साङ्ख्य आचार्याणां नामानि सन्ति। सनकश्च सनन्दश्च तृतीयश्च सनातनः, आसुरिः कपिलश्चैव वोढुः पञ्चशिखस्तथा इत्येते ब्रह्मणः पुत्राः सप्त प्रोक्ता महर्षयः। सप्त साङ्ख्याचार्याः अस्मिन् श्लोके उक्ताः, किन्तु ग्रन्थः अस्यापि प्रणीतः कोऽपि नोपलभ्यते। अनन्तरम् आगच्छति पञ्चशिखः। आसुरिरपि पञ्चशिखाय, आसुरेः शिष्यः भवति पञ्चशिखः। पञ्चशिखाचार्येण प्रणीतः ग्रन्थः यद्यपि नोपलभ्यते, किन्तु तदीयानि वाक्यानि, तदीयानि सूत्राणि तत्र तत्र उदाह्रियन्ते। विशिष्य योगभाष्ये बहुत्र पञ्चशिखाचार्याणां सूत्राणि उदाहृतानि। तेन वयम् अवश्यम् अनुमातुं शक्नुमः कश्चन महान् ग्रन्थः, प्रमाणभूतः ग्रन्थः आसीत् इति। अनन्तरं महाभारतादिग्रन्थेष्वपि पञ्चशिखाचार्यस्य उल्लेखः दृश्यते। तत्र तत्र संवादेषु पञ्चशिखाचार्यः आयाति। ततः परम् आसुरिरपि पञ्चशिखाय, तेन च बहुधा कृतं तन्त्रम् इति वदति ईश्वरकृष्णः। अनन्तरं पञ्चशिखाचार्यस्य साक्षात् शिष्यः कः आसीत् इति तु प्रमाणं नोपलभ्यते, किन्तु ततः परं गुरुशिष्यपरम्परया यद्यपि साङ्ख्यविद्या प्रसृता जाता, केषाञ्चन आचार्याणाम् उल्लेखः बहुषु ग्रन्थेषु लभ्यते। ते के, तदीयाः ग्रन्थाः के इति तु तथा वयं निश्चप्रचं वक्तुं न शक्नुमः। तथापि तादृशाः ते आचार्याः अनेके आसन् इति तु अनुमातुं शक्नुमः। तत्र अनेके विन्ध्यावासः,
अनन्तरं वार्षगण्यः इति कश्चिदाचार्यः, जैगीषव्यः इत्यपि आचार्यः आसीत्। आवट्यजैगीषव्यसंवादः उल्लिखितः व्यासभाष्ये। एवम् असितः, देवलः, जनकः, याज्ञवल्क्यः अनेके आसन्। देवलः इति कश्चित् धर्मसूत्रकारः, सोऽपि साङ्ख्यसिद्धान्तम् आदृतवान् इति उल्लेखः शाङ्करभाष्येपि दृश्यते, किन्तु तेन प्रणीत साङ्ख्यग्रन्थः कोऽपि नोपलभ्यते। अनन्तरम् ईश्वरकृष्णस्तु महान् साङ्ख्याचार्यः। शङ्करभगवत्पादैरपि ईश्वरकृष्णप्रणीत साङ्ख्यकारिका उद्धृता साङ्ख्यमतानुवादकाले, न तु साङ्ख्यसूत्रं, कारिका उद्धृता। अतः अयं तु अत्यन्तं प्रमाणभूतः ग्रन्थः, प्राचीनश्च। ईश्वरकृष्णविरचिता साङ्ख्यकारिका सर्वत्र अद्यापि साङ्ख्यसिद्धान्तानां विवरणकाले साङ्ख्यकारिका उद्धूयते, तत्र प्रामाण्यं विद्यते। इतरग्रन्थास्तु प्रायः साङ्ख्यकारिकायाम् उक्तमेव अर्थम् अनुसरन्ति। अस्याः साङ्ख्यकारिकायाः प्रसिद्धं व्याख्यानं भवति साङ्ख्यतत्त्वकौमुदी। सर्वतन्त्रस्वतन्त्राः वाचस्पतिमिश्राः, तेषां तु बहुषु दर्शनेषु ग्रन्थाः सन्ति, प्रमाणभूताः ग्रन्थाः भवन्ति सर्वे। तत्त्वकौमुदी इति अस्याः व्याख्यानं। यदि तत्त्वकौमुदी न भविष्यत्, साङ्ख्यसिद्धान्तानां बहूनाम् अवगमने अत्यन्तं क्लेशः स्यात्। तत्र स्फुटं साङ्ख्यकारिकार्थः गुरुतः। वाचस्पतिमिश्राणाम् इयं साङ्ख्यतत्त्वकौमुदी। अनन्तरम् अन्ये केचन आचार्याः तत्र व्याख्यानं कृतवन्तः, यथा माठरवृत्तिः इति काचित् व्याख्या वर्तते, जयमङ्गला इति व्याख्यानं वर्तते, व्यासभाष्यं वर्तते, युक्तिदीपिका इति व्याख्यानमस्ति। एवम् इतोपि बह्व्यः व्याख्याः अद्यापि निर्मीयमाणाः सन्ति, प्राचीनकालादारभ्य अद्यापि निर्मीयमाणाः सन्ति। एवञ्च बह्वीनां व्याख्यानां निर्माणमेव द्योतयति यत् साङ्ख्यकारिकायाः प्राधान्यं प्रामाण्यञ्च। ईश्वरकृष्णेन विरचिता इयं साङ्ख्यकारिका। अनन्तरं साङ्ख्याचार्येषु कश्चन आगच्छति विज्ञानभिक्षुः। विज्ञानभिक्षुः कश्चन विलक्षणः साङ्ख्याचार्यः। कुतः इति चेत् अयं यद्यपि आधुनिक इति कारणेनैव वेदान्तस्य प्रभावोऽपि अस्य जातः। यद्यपि साङ्ख्यदर्शनम् अन्यत्, वेदान्तदर्शनम् अन्यत्, अनयोः मिश्रणं न कृतं। यद्यपि प्रसिद्धाः वाचस्पतिमिश्राः, तैः वेदान्तदर्शने भामती ग्रन्थः विरचितः। एवमेव अन्येषु दर्शनेषु साङ्ख्यदर्शने तैः तत्त्वकौमुदी विरचिता। किन्तु तत्त्वकौमुद्यां यदा साङ्ख्यसिद्धान्तानां निरूपणं कुर्वन्ति, तदा मध्ये वेदान्तार्थम् आनीय न योजयन्ति। एवमेव वेदान्तदर्शनस्य सिद्धान्तनिरूपणकाले न साङ्ख्यतत्त्वानि आनीय योजयन्ति। इदं तेषां वैशिष्ट्यं। प्राचीनानाम् आचार्याणाम् इदं वैशिष्ट्यम्, अन्येषामपि भवति। किन्तु विज्ञानभिक्षुना किं कृतं, साङ्ख्यं वेदान्तः, अनयोः मिश्रणं बहुत्र कृतम्। अतः वाचस्पतिमिश्राणां या व्याख्यानपद्धतिः, तां पद्धतिं त्यक्त्वा अनेकत्र वाचस्पतिमिश्राणां सिद्धान्तं खण्डयित्वा च अनेकत्र अन्यथा एते स्वीयं निरूपणं कुर्वन्ति। तत्र विज्ञानभिक्षुकृतेषु ग्रन्थेषु प्रमुखः ग्रन्थः भवति साङ्ख्यप्रवचनभाष्यं। साङ्ख्यसूत्राणां साङ्ख्यप्रवचनभाष्यम् इति प्रमुखः ग्रन्थः। इतोपि एतैः अनेके ग्रन्थाः विरचिताः सन्ति। उपनिषदामपि व्याख्यानम् एतैः कृतमिति श्रूयते, बह्वीनाम् उपनिषदां। वेदान्तशास्त्रेपि एतेषां व्याख्यानं विज्ञानामृतभाष्यमिति वर्तते। एवं योगशास्त्रेपि वर्तते। भगवद्गीताटीकापि एतैः विरचिता। एवमेव साङ्ख्यसारः, योगसारसङ्ग्रहः इत्यादयः ग्रन्थाः। विज्ञानामृतभाष्यं वेदान्तभाष्यं, साङ्ख्यप्रवचनभाष्ये तु एतैः आदितः तत्र तत्र वाचस्पतिमिश्राणां मतं खण्डयित्वा स्वीयः सिद्धान्तः स्थाप्यते। किन्तु विज्ञानभिक्षुसिद्धान्ते अवश्यं वेदान्तस्य प्रभावः दृश्यते। वेदान्तवाक्यान्यपि आदाय तत्र तत्र योजयन्ति। वस्तुतः प्राचीनेषु साङ्ख्यग्रन्थेषु वेदान्तवाक्यानि आदाय तेषां योजनं
अत्यन्तं न्यूनं कृतं। किन्तु भगवत्पादाः शङ्कराचार्याः एवं वदन्ति, साङ्ख्याः अथवा साङ्ख्यादयः स्वीयसिद्धान्तम् उपोद्बलयितुं वेदान्तवाक्यान्यपि आनयन्ति इति। किन्तु वेदान्तवाक्यानां व्याख्यानमेव न मुख्यं कार्यं साङ्ख्यानम्। अतः विज्ञानभिक्षुणा कृतं तु कार्यं किञ्चित् विलक्षणमेव भवति इति अस्माभिः अवगन्तव्यम्। एवं विज्ञान अद्य तु इदानीं तु तथा प्रमाणभूतानां साङ्ख्यदर्शने प्रमाणभूतानां ग्रन्थानां निर्माणं न्यूनमेव वर्तते। तथापि साङ्ख्यदर्शनम् इत्युक्तौ साङ्ख्यकारिका, तत्त्वकौमुदी इत्येतत्तु उभयम् अस्माभिः दृढतया प्रमाणतया स्वीकर्तव्यम्। अत्र साङ्ख्याः एवं ज्ञानिनः भूत्वापि, प्राचीनाः भूत्वापि वेदान्तदर्शने कुतः निराकृताः इति कश्चन प्रश्नः स्यात्। तत्र उत्तरं स्पष्टं वर्तते। प्राचीने काले साङ्ख्यैः तथा उपनिषद्वाक्यानां विषये आदरः न कृतः। ते तु तार्किकाः, तर्केण साधयन्ति। तथा क्रियमाणे अनेकत्र उपनिषद् विरोधस्तु भवति, वेदान्तविरोधः। तर्हि वेदान्तविरुद्धं साङ्ख्यमतम् इदम् उपादातुं न शक्यते इति शङ्करभगवत्पादाः तेषां निराकरणं कुर्वन्ति। साङ्ख्यशब्दं यदा स्वीकृत्य विचारयामः, ज्ञानिनः इति तु अस्त्यैव। तत्र यथा भगवद्गीतायां ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनः, साङ्ख्याः ज्ञानिनः इति वर्तते एव, तत्र तु विचारो नास्ति। तथापि साङ्ख्याः वेदविरुद्धं वदन्ति चेदेव तेषां निराकरणं कृतम् इति तु अस्माभिः मन्तव्यम्। साङ्ख्यशब्दार्थः ज्ञानी इत्यर्थः, अतः तेषां खण्डनं न इति न। ज्ञानिनः वेदमार्गानुसारिणः भवेयुः इति शङ्करभगवत्पादानाम् आशयः। अतः प्रधानमूलनिबर्हणन्यायेन तेषां निराकरणं कृतं वर्तते। इतः परं किञ्चित् योगदर्शने वयं विचारयामः। साङ्ख्ययोगदर्शनयोः अनेकत्र सिद्धान्ते साम्यं पश्यामः। यद्यपि साङ्ख्यशास्त्रे तत्त्वानां यथा विस्तरेण निरूपणं क्रियते, तथा योगदर्शने न क्रियते। नास्ति साङ्ख्यसमं ज्ञानं, नास्ति योगसमं बलं। साङ्ख्यशास्त्रे तत्त्वानि प्रतिपादितानि, तेषां तत्त्वानां स्वरूपं ज्ञातव्यम्। एवं तत्त्वाभ्यासात् इति वदति ईश्वरकृष्णः। एवं तत्त्वाभ्यासात् नास्मि न मे नाहमित्यपरिशेषम् अविपर्ययाद् विशुद्धं केवलमुत्पद्यते ज्ञानं, विशुद्धं ज्ञानम् उत्पद्यते तत्त्वाभ्यासात्। विशुद्धं ज्ञानं नाम इदमेव स्वस्वरूपं प्रकृतिपुरुषविवेकः। एवञ्च विवेकख्यातिः यदि सम्पादनीया तर्हि तदर्थं महान् प्रयत्नः करणीयः। सः मार्गः कः इति तु साङ्ख्यशास्त्रे विस्तरेण निरूपणं नास्ति। तदर्थम् अस्माभिः अवश्यं योगदर्शने आगन्तव्यम्। योगदर्शने तु साङ्ख्यदर्शने यथा तत्त्वानां निरूपणं कृतं, तथा निरूपणे प्राधान्यं नास्ति। किन्तु विवेकख्यातिः इति यत् पूर्वमुक्तं, विवेकख्यातिसम्पादनाय के प्रयत्नाः करणीयाः, तत्र के उपायाः सन्ति, तदर्थं योगशास्त्रं प्रवृत्तं। तर्हि योगशास्त्रस्य आरम्भः कथं जातः इति चेत् उपनिषदि तु वर्तते एव, किन्तु उपनिषत्सु अनेकेषु अर्थेषु योगशब्दः प्रयुक्तः। गीतायामपि तथैव वर्तते। योगशब्दार्थः कः इति तथा सर्वत्र ऐकरूपेण वक्तुं न शक्नुमः। योगशब्दार्थः कः? यदा योगदर्शनं स्वीकृत्य विचारयामः तदा तु योगसमाधिः। योगः संयोगः इत्यपि केचन वदन्ति। संयोगो योग इत्युक्तः जीवात्मपरमात्मनः, किन्तु संयोगार्थे योगदर्शने योगशब्दः न प्रयुज्यते। कुतः? युज् समाधौ इति धातोः निष्पन्नः अयं शब्दः, एवञ्च योगसमाधिः। किन्तु अन्येष्वपि अर्थेषु अस्मिन् दर्शने दर्शनान्तरे वा योगशब्दः प्रयुज्यते। योगदर्शनानुसारं योगसमाधिः। कः अस्य प्रवर्तकः? तदा झटिति अस्माकं मनसि आयाति भगवान् पतञ्जलिः। भगवता पतञ्जलिना अस्य योगदर्शनस्य प्रारम्भः कृतः। किन्तु पतञ्जलेः पूर्वमपि
योगिनः आसन्, योगविद्या आसीत्, अतएव अथ योगानुशासनम् अनुशासनं पूर्वमपि आचार्याः आसन् योगाचार्याः, तैः उपदिष्टम् एव अर्थं भगवान् पतञ्जलिः सूत्रेण उपनिबबन्ध इति वक्तुं शक्नुमः। तर्हि कः प्रवर्तकः? तत्र वाचस्पतिमिश्रैः उच्यते हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः। हिरण्यगर्भः योगविद्यायाः प्रवर्तकः। अयं हिरण्यगर्भः कः इति तु पुनः विचारः कर्तव्यः। किन्तु हिरण्यगर्भेण समारब्धा इयं योगविद्या। योगविद्यां तां सूत्रोपनिबद्धाञ्चकार भगवान् पतञ्जलिः। भगवता पतञ्जलिना प्रणीते योगदर्शने 4 अध्यायाः सन्ति। अयं विषयः प्रसिद्धः। तत्र समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः 4 पादाः सन्ति। योगदर्शनस्य भाष्यं व्यासभाष्यं, तस्य च अनेकानि व्याख्यानानि सन्ति। प्रसिद्धं व्याख्यानं भवति तत्त्ववैशारदी। आचार्यैः वाचस्पतिमिश्रैः विरचिता इयं व्याख्या। तत्त्ववैशारद्याः अपि पातञ्जलरहस्यमिति व्याख्यानं वर्तते। पुनः योगभाष्यस्य अनेकानि व्याख्यानानि, तत्र भास्वती इति व्याख्यानमस्ति। विज्ञानभिक्षुप्रणीतं वार्तिकं। विज्ञानभिक्षुः अत्रापि पूर्वदेव वाचस्पतिमिश्राणां यः सिद्धान्तः, तं सिद्धान्तं किञ्चित् अन्यथा यो वदति, तस्य खण्डनमपि क्वचित् कृत्वा स्वीयरीत्या व्याख्यानं करोति। वार्तिकमिति तस्य नाम। अनन्तरम् अन्यानि बहूनि व्याख्यानानि सन्ति। योग भोजवृत्तिः, सदाशिव ब्रह्मेन्द्रसरस्वतीभिः कृतं व्याख्यानम् इति योगशास्त्रे पातञ्जलयोगदर्शनानुसारिणः इमे ग्रन्थाः। अन्येपि ग्रन्थाः सन्त्येव। तत्र वयं पश्यामः हठयोग प्रदीपिका इति प्रसिद्धं व्याख्यानं। तत्रापि अनेके प्रवर्तकाः। तत्र तु हठविद्यां हि मत्स्येन्द्र गोरक्षाद्या विजानते, स्वात्मारामोऽथवा योगी जानीते तत्प्रसादतः इति हठविद्याप्रवर्तकानाम् अनेकेषाम् आचार्याणाम् उल्लेखः कृतः। एवं घेरण्डसंहिता इति कश्चन प्रसिद्धः ग्रन्थः। योगवासिष्ठम् इति तु ग्रन्थः वर्तते। तत्र तु क्वचित् योगः, क्वचित् साङ्ख्यं, क्वचित् वेदान्तः। पुराणेष्वपि तथैव। पुराणेष्वपि बहुत्र यदा एवं जगत् सृष्टिविषयं स्वीकृत्य विचारयामः, साङ्ख्ययोगमतम् आश्रित्यैव सृष्टेः वर्णनं क्रियते। प्रधानमेव प्रपञ्चरूपेण परिणामं प्राप्नोति इति पुराणेषु दृश्यते। किन्तु अस्माभिः तत्र इदं ज्ञातव्यम्, इदं निरीश्वरं कापिलं साङ्ख्यमतं नास्ति। यतः पुराणानि तु ईश्वरस्य वर्णनं कर्तुम्, ईश्वरप्रतिपादनमेव। ईश्वरः इत्युक्तौ परमात्मा इत्यर्थः। परमात्मनः अनेकधा अनेकैः प्रकारैः परमात्मनः स्वरूपं वर्णयितुमेव पुराणानां प्रवृत्तिः। अतः तत्र तु निरीश्वरसाङ्ख्यमतस्य प्रसक्तिर्नास्त्येव। सेश्वरं साङ्ख्यमतं तत्र वर्ण्यते। अतः एवमपि वयम् ऊहितुं शक्नुमः यत् पूर्वं तु साङ्ख्यमतं निरीश्वरम् आसीत्। अनन्तरं गच्छति काले तत्र ईश्वरस्य निरूपणं तु न्यूनतायै स्यात् इति मत्वा कैश्चित् आचार्यैः ईश्वरोऽपि साङ्ख्यानां सम्मतः इति वदन्ति। किन्तु यदि ईश्वरः सम्मतः स्यात्, ईश्वरस्य निराकरणं साङ्ख्यग्रन्थेषु न क्रियेत। किन्तु निराकरणं कृतं, प्रतिपादनं तु न कृतं। यदि ईश्वरः तेषां सम्मतः स्यात् तर्हि प्रकृतेः सर्वकर्तृत्वं भज्यते। अतः योगदर्शनस्य ईश्वरः सम्मतः, न तु साङ्ख्यदर्शनस्य। एवञ्च पुराणेष्वपि साङ्ख्यविद्या गुरुशिष्यपरम्परया आसीत् इति वयं ज्ञातुं शक्नुमः। किन्तु गच्छति काले किं जातं, यदा एवम् एकं वाक्यं वर्तते खलु, तावद् गर्जन्ति शास्त्राणि यावद् वेदान्तकेसरि। वेदान्तदर्शनस्य प्रतिष्ठा यदा जाता तदा साङ्ख्यदर्शनेपि प्रतिष्ठा न्यूना जाता। कुतः? प्राधान्येन साङ्ख्यमतं निराक्रियते वेदान्तिभिः। वेदान्तदर्शनं तु एतादृशं दर्शनं वर्तते, तत्र श्रुति स्मृति पुराणेतिहासानां कुत्रापि विरोधो नास्ति।
सर्वस्यापि अविरोधं सम्पाद्य निरूपणं क्रियते वेदान्तदर्शने। तर्हि किं साङ्ख्यदर्शने तथा न क्रियते, किं वा योगदर्शने न क्रियते इति चेत् साङ्ख्यदर्शनस्य तत्त्वप्रतिपादनं मुख्यं कार्यं, पुरुषस्य भोगापवर्गार्थं या प्रकृतिः प्रवर्तते तस्याः निरूपणं क्रियते, किन्तु श्रुतिस्मृत्यादीनां व्याख्यानं तत्र न क्रियते। श्रुतिः यद्यपि प्रमाणत्रयं साङ्ख्यैः अङ्गीकृतं, तत्र दृष्टं प्रत्यक्षम्, अनन्तरम् अनुमानम्, अनन्तरम् आप्तश्रुतिः इति यद्यपि श्रुतिरपि प्रमाणतया अङ्गीकृता वर्तते, किन्तु स्वयम् आदिमकारिकायाम् ईश्वरकृष्णः वदति, दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतु, दुःखत्रयस्य निवर्तकं साधनं किम्? तत्र सः इतरेषाम् उपायानां निराकरणं कुर्वन् दृष्टवदानुश्रविकः इति वदति। दृष्टवदानुश्रविकः नाम दृष्टाः उपायाः यथा दुःखत्रयस्य निवर्तकाः न भवन्ति, तथैव आनुश्रविकः अपि उपायः दुःखनिवर्तको न भवति। दृष्टवदानुश्रविकः स ह्यविशुद्धिक्षयातिशययुक्तः। तत्र अविशुद्धिः, अशुद्धिः, क्षयः, अतिशयः इति त्रीन् दोषाः साङ्ख्यानां कर्मणः मोक्षं प्रति कारणत्वं न। कर्म मोक्षं प्रति वेदान्तेपि कर्मणः साक्षात् मोक्षसाधनत्वं न प्रतिपाद्यते, किन्तु वेदान्ते अयं विशेषः कर्मणां परम्परया मोक्षसाधनत्वम् अङ्गीक्रियते। चित्तस्य शुद्धये कर्म इति प्रसिद्धं वाक्यं भगवत्पादानां। किन्तु साङ्ख्यदर्शने तु कर्मणां निराकरणं क्रियते। साक्षात् कर्मणः साधनत्वं नास्ति इति तु वेदान्तदर्शनेऽप्यस्ति, किन्तु परम्परया अङ्गीकृतं। साङ्ख्यदर्शने तु परम्परयापि कर्मणां साधनत्वं नाङ्गीक्रियते। दृष्टवदानुश्रविकः, आनुश्रविकः उपायः यागादिः सोऽपि दुःखत्रयनिवर्तको न भवति, यद्यपि वेदः तेषां सम्मतः। एवञ्च वेदोक्तकर्मभिः दुःखत्रयनिवृत्तिः कैवल्यं तन्न सम्पादयितुं न शक्यते। वेदः प्रमाणम्, अत एव उपनिषद्वाक्यानाम् उल्लेखः तत्र तत्र क्रियते। ब्रह्मसूत्रग्रन्थे प्रथमाध्याये 4थः पादः वर्तते। तत्र तस्मिन् पादे इदमेव मुख्यं कर्म, साङ्ख्याः यथा वेदान्तवाक्यानां व्याख्यानं कुर्वन्ति तस्य निराकरणं। कथं साङ्ख्याः कुर्वन्ति? तत्र साङ्ख्य मतप्रसिद्धानि तत्त्वानि 24 तत्त्वानि, 24 तत्त्वानां क्वचित् उपनिषत्स्वपि उल्लेखः दृश्यते। यत्र क्वापि स्वतत्त्ववाचकशब्दः दृश्यते तदेव वाक्यम् आनीय साङ्ख्याः प्रदर्शयन्ति। यथा इदानीं प्रधानकारणवादिनां साङ्ख्यानां प्रधानस्य अपरं नाम भवति अव्यक्तम्। अव्यक्तम् इति शब्दः वर्तते उपनिषत्सु। तर्हि अव्यक्तं नाम प्रधानम्। इदं प्रधानं श्रौतम्। श्रुतौ अस्य उल्लेखः दृश्यते। यथा कठोपनिषदि महतः परम् अव्यक्तम्, अव्यक्तात् पुरुषः परः, पूर्वं त्यजन्तु परं त्यजन्तु, एकम् इदं वाक्यं स्वीकृत्य यदि विचारयामः तर्हि महतः परम् अव्यक्तम्, अव्यक्तात् पुरुषः परः इदं वाक्यं तु साङ्ख्य सिद्धान्तप्रतिपादकम् इति आपाततः प्रतिभाति। कुतः? महतः परम् अव्यक्तं, महत्तत्वम्, अव्यक्तं नाम प्रधानम्, अनन्तरं चेतनः यदर्थं तत् प्रधानं प्रवर्तते सः चेतनः पुरुषः। किन्तु एतादृशानां वाक्यानां यथा साङ्ख्यै अर्थः वर्ण्यते तस्य अनुवादं कृत्वा खण्डयन्ति शङ्करभगवत्पादाः। कुतः? तत्र उपक्रमादिकम् आलोचनीयं। कथमस्य ग्रन्थस्य उपक्रमो जातः तद्दृष्ट्वा खलु अस्य वाक्यस्य वर्णनं कर्तव्यम्। अतः अत्र अव्यक्तं महत्तत्वम्, अनन्तरम् अव्यक्तं महत् पुरुषः, एते शब्दाः साङ्ख्यसम्मत तत्त्ववाचकाः न भवन्ति। इतोपि अनेकानि तत्र वाक्यानि सन्ति इतरेषु अधिकरणेषु।
मतसिद्धान्त अनुवादकं वाक्यम् इति तेषां सम्मतम् अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजा सृजमानां अजो नित्यशाश्वतोऽयं अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजा सृजमानां स्वरूपाः अजो ह्येको जुषमाणोऽनुशीत् जहात्येनां भुक्तभोगामजून्य। अत्र तु इदं वाक्यं यदा वयम् आपाततः विचारयामः साङ्ख्यतत्त्वप्रतिपादकमिदं वाक्यम् इत्येव भाति। अजाम् एकाम् अजा न जायते मूलप्रकृतिः सा एकाम् एका सा अजाम् एकां लोहितशुक्लकृष्ण लोहित इत्युक्तौ रजोगुणः लोहितशुक्ल सत्त्वगुणः कृष्ण तमोगुणः एवञ्च सत्त्वरजस्तमोगुणात्मिका प्रकृतिः लोहितशुक्लकृष्णरूपा बह्वीः प्रजाः बहूनि तत्त्वानि सृजति। अनन्तरम् अजो ह्येको जुषमा अजः उत्पत्तिरहितः कश्चित् अज्ञानी पुरुषः भोगार्थम् एनां प्रकृतिम् अनुसरति जहात्येनां भुक्तभोगामजोन्यः। यदा भोगे विरक्तः अपवर्गं प्रार्थयते पुरुषः भोगापवर्ग समाप्तौ तां प्रकृतिं त्यजति जहाति। साङ्ख्यसिद्धान्तप्रतिपादकमिति आपाततः प्रतिभाति किन्तु इदं तथा तस्मिन् अर्थे नास्ति इति भगवत्पादाः खण्डयन्ति। तत्र तु त्रिगुणात्मिका प्रकृतिः नाम वेदान्तरीत्या मायाख्या प्रकृतिः। या प्रकृतिः इतरत्र उपनिषत्सु तेजोबन्न शब्दैः उच्यते। यथा छान्दोग्यषष्ठाध्याये एकैव परा देवता आदौ तेजः सृजति अनन्तरम् अपः सृजति अनन्तरम् अन्नं पृथिवी एवञ्च छान्दोग्योपनिषदि तेजोबन्नरूपा या प्रकृतिरुक्ता सा प्रकृतिः अभिप्रेता न तु साङ्ख्यानाम्। एवम् अन्यानि यावन्ति वाक्यानि साङ्ख्यैः प्रमाणतया प्रदर्शितानि सन्ति तानि वाक्यानि तदनु अनुकूलतया न सन्ति। उपनिषद्वाक्यानि तु केवलम् अद्वितीयं ब्रह्म प्रतिपादयन्ति इति तस्मिन् पादे शङ्करभगवत्पादैः दर्शितम्। तत्र योगविषये शङ्करभगवत्पादानां का दृष्टिः इत्युक्तौ योगस्य तथा निराकरणं न कृतं किन्तु श्रुतिविरुद्धं तु निराक्रियते इति तैरुक्तं। किन्तु देवताधिकरणे यथा तैरुच्यते योगस्य योगोऽपि अणिमाद्यैश्वर्यप्राप्तिफलः न शक्यते सहसा प्रत्याख्यातुम् इति भगवत्पादानां वाक्यं। योगस्य माहात्म्यं तैः न निराक्रियते। योगस्य माहात्म्यं तत्र श्वेताश्वतर उपनिषदि अन्यत्र वा यद् माहात्म्यम् उक्तं न तस्य जरा न तस्य रोगो न मृत्युः प्राप्तस्य योगाग्निमयं शरीरं प्राप्तस्य दुःख जरादिकं न भवति इति यद् श्वेताश्वतर उपनिषदि उक्तं तस्य उद्धरणं कृतं भगवत्पादैः। अनन्तरं तैः तत्र योगदर्शनस्य अनुवादकाले अथ तत्त्वदर्शनोपायो योगः इति वाक्यम् उदाहृतम्। वस्तुतः शङ्करभगवत्पादैः उदाहृतम् इदं वाक्यं कुत्र अस्ति इति विचार्यमाणे न साङ्ख्यकारिकायां वर्तते न वा साङ्ख्यसूत्रे वर्तते। किन्तु प्राचीनाः अनेके साङ्ख्यग्रन्थाः आसन् इति एतेन वयं ज्ञातुं शक्नुमः। यद्यपि प्राचीनत्वादेव इदानीं ते ग्रन्थाः नोपलभ्यन्ते किन्तु ते ग्रन्थाः आसन्। अत एव साङ्ख्यमतस्य प्रसिद्धिः अस्माभिः ऊहितुं शक्यते। अस्मिन् काले पुनः वेदान्तदर्शनस्य प्रभावात् साङ्ख्यदर्शनस्य प्रतिष्ठायां न्यूनता जाता। किन्तु यदि वेदान्तिनां यः विवर्तवादः साङ्ख्यानां तु परिणामवादः वेदान्तिनां विवर्तवादानुसारम् औपनिषदः सिद्धान्तः भवति अद्वितीयः आत्मा उपनिषदां सिद्धान्तः अद्वैत साङ्ख्यास्तु द्वैतिनो हि ते साङ्ख्याः योगाश्च साङ्ख्याः एवं योगाः एते द्वैतिनः एकमेव ब्रह्मसत्यं जगन्मिथ्या अयं सिद्धान्तस्तु यः उपनिषदि प्रतिपादितः साङ्ख्यानां न सम्मतः। अतः साङ्ख्यमतस्य निराकरणं क्रियते। किन्तु साङ्ख्ययोगदर्शनयोः बहवः अस्मिन् काले तु योगस्य माहात्म्यं बहुधा प्रसिद्धं वर्तते। किन्तु एवमपि अस्माभिः ज्ञातव्यम् अस्मिन् काले योगः इत्युक्तौ केवलम् आसनम् अथवा प्राणायामः।
अष्टसु अङ्गेषु एतत्तु यमनियमासन प्राणायामपर्यन्तं जनाः अयं योगः इति जानन्ति। ततः परं प्रत्याहार धारणा ध्यान समाधिपर्यन्तं तु योगशब्दस्य प्रसिद्धिः तत्र नास्ति। वस्तुतः योगः समाधिः। तर्हि आसनं वा भवतु प्राणायामो वा अथवा यः शारीरः परिश्रमः सर्वस्यापि कुत्र गन्तव्यं? योगश्चित्तवृत्तिनिरोधः। चित्तवृत्तिनिरोधः इति यदिदं मुख्यं फलम्। एतत् प्राप्तुम् इतरे उपायाः नाम आसन ध्यान प्राणायामादयः उपयुज्यन्ते। अतः अस्मिन् काले यद्यपि प्रसिद्धिर्नास्ति तथापि योगशब्दस्य अयमेव अर्थः वर्तते। तावत्पर्यन्तं गन्तुम् इदं सर्वम् अस्मभ्यम् उपकरोति इति स्थितिः। एवं आहत्य यदा विचारयामः साङ्ख्यदर्शनं योगदर्शनम् इदं द्वयम् अस्माभिः अवश्यं ज्ञातव्यं। तस्मिन् ज्ञाते एव अग्रे वयं गन्तुं शक्नुमः। नास्ति साङ्ख्यसमं ज्ञानं नास्ति योगसमं बलम्। एकत्र भवन्तः शाङ्करं वेदान्तदर्शनं पार्श्वे संस्थाप्य विचारयन्तु, पुराणम् इतिहासं वा पश्यन्तु, प्राचीनग्रन्थान् पश्यतु, साङ्ख्ययोगदर्शनयोः महती प्रतिष्ठा वर्तते। महती प्रतिष्ठा वर्तते अथवा महती प्रतिष्ठा आसीत्, तथा निरूपणं तत्र वर्तते। तदीयाः अनेके सिद्धान्ताः वेदान्तदर्शनेपि अङ्गीकृताः। अर्थात् यद् वेदान्तदर्शनं साङ्ख्यमतस्य निराकरणं करोति तस्मिन्नपि वेदान्तदर्शने साङ्ख्ययोगसिद्धान्तयोः अंशतः अनुसरणं कृतं। यथा तत्र एकम् उदाहरणतया उच्यते पुरुषस्य असङ्गत्वं। पुरुषः असङ्गः इति बहुत्र साङ्ख्यदर्शने निरूप्यते। पुरुषः असङ्गः इदं वेदान्तिनाम् अत्यन्तम् अनुकूलं वर्तते। असङ्गो ह्ययं पुरुषः। बृहदारण्यकोपनिषदि वर्तते असङ्गो ह्ययं पुरुषः असङ्गो न हि सज्जते इत्यपि। पुरुषस्य असङ्गत्वं साङ्ख्ये यत् प्रतिपादितं तद् वेदान्तिनाम् अत्यन्तम् अनुकूलं सम्मतं। पुरुषस्य असङ्गत्वमेव प्रतिपाद्यते वेदान्तिभिरपि। एवं विचार्यमाणे उपनिषत् वाक्येषु अनेकत्र उक्ताः अर्थाः यद्यपि साक्षात् केचन अर्थाः ततः गृहीताः। यद्यपि नोद्धृतं वेदान्तदर्शने अथवा मीमांसादर्शनेपि तथैव साक्षात् वेदवाक्यमेव उद्धृत्य विचारः क्रियते। साङ्ख्यैः यद्यपि तथा न कृतं किन्तु अर्थतः क्वचित् उपनिषदनुसरणं तैरपि कृतम् इति ऊहितुं वयं शक्नुमः। एवञ्च अयम् एकः मुख्यसिद्धान्तः पुरुषस्य असङ्गत्वम्। अपरः मुख्यसिद्धान्तः वर्तते सत्कार्यवादः। सत्कार्यवादः साङ्ख्यानां कश्चन महान् सिद्धान्तः। सः वेदान्तिभिः स्वीकृतः। कोऽयं सत्कार्यवादः? अत्यन्तं संक्षेपेण वदामश्चेत् सतः सज्जायते। उत्पत्तेः पूर्वमपि कार्यमासीत्, कारणरूपेण आसीत्। तत् कारणमेव कार्याकारेण परिणमते। सूक्ष्मरूपेण विद्यमानं कार्यं स्थूलरूपं प्राप्नोति। यदि सूक्ष्मरूपे वर्तते तर्हि कारणं, यदि स्थूलं रूपं प्राप्नोति तर्हि कार्यम्। एवञ्च उत्पत्तेः पूर्वमपि कार्यस्य अवस्थितिः सत्कार्यवादस्य अयमाशयः। इदं वेदान्तिनामपि सम्मतम्। उत्पत्तेः पूर्वमपि विद्यमानं कार्यं, सूक्ष्मरूपेण विद्यमानं कार्यं पश्चादाविर्भवति। तत्र वेदान्तिनां विरोधो नास्ति। आरम्भणाधिकरणे एकं इति वाक्यं वर्तते। तत्र कार्यकारणयोः भेदो नास्ति इत्यर्थः। तत्र इदमपि हेतुः क्रियते सत्त्वाच्चावरस्य अवरकालीनस्य कार्यस्य सत्त्वात् उत्पत्तेः प्रागपि विद्यमानत्वात्। उत्पत्तेः प्रागपि कार्यस्य कारणात्मना विद्यमानत्वात् कार्यकारणयोः भेदो नास्ति। अयं सत्कार्यवादिनाम् आशयः। इदं साङ्ख्यानामपि सम्मतम्, एवं वेदान्तिनामपि सम्मतम्। एवं श्रुत्यविरुद्धाः अंशाः वेदान्तिभिरपि गृहीताः। अत एव इतरदर्शनानां निराकरणं यथा क्रियते तथा साङ्ख्ययोगदर्शनयोः निराकरणं कर्तुं न शक्यते। यथा वैशेषिकदर्शनं। वैशेषिकदर्शनं तु अत्यन्तमेव शङ्करभगवत्पादैः निराकृतम्। अपरिग्रहाच्चात्यन्तम् अनपेक्षा इति वदन्ति। अर्थात् साङ्ख्ययोगदर्शनयोः क्वचित् स्वीकृतिर्वर्तते अंशतः,
वैशेषिकदर्शनस्य तु केनापि महर्षिणा केनापि प्राज्ञेन वैशेषिकदर्शनस्य स्वीकृतिः भवितुं नार्हति। तत्रापि कारणं तेरुच्यते वेदं ते नानुसरन्ति। न हि वैशेषिकाः उपनिषदम् अनुसृत्य सिद्धान्तं स्थापयन्ति। अतः साङ्ख्ययोगदर्शनयोः निराकरणं केवलम् अंशतः कर्तव्यं, न तु सर्वात्मना। तत्र उपनिषत्सु अद्वैतं प्रतिपाद्यते, साङ्ख्येस्तु द्वैतं प्रतिपाद्यते। उपनिषदि आत्मनः ऐक्यमुच्यते, साङ्ख्यैस्तु पुरुषाः बहवः इत्युच्यते। एवं पुरुषाः बहवः साङ्ख्यमते, वेदान्ते एकः। अनन्तरं ब्रह्मैव जगत्कारणमित्युच्यते वेदान्ते, साङ्ख्यमते तु प्रधानमेव जगत्कारणमित्युच्यते। एवं केचन विरुद्धाः अंशाः सन्ति। तथापि सर्वात्मना साङ्ख्ययोगदर्शनयोः निराकरणं कर्तुं न शक्यते। तस्मात् अवश्यम् इदं साङ्ख्ययोगदर्शनं विशिष्य ज्ञातव्यं। विशिष्य ज्ञातव्यम् इत्यस्य शास्त्राणां तु अध्ययनं बहुत्र प्रचलति, यथा व्याकरणं, साहित्यम्, अन्यद्वा शास्त्रं। साङ्ख्ययोगदर्शनयोः तथा ग्रन्थाः अपि न्यूनाः सन्ति, अध्ययन अध्यापनपरम्परा अपि न्यूना वर्तते। किन्तु इदम् अवश्यं ज्ञातव्यं। यः साङ्ख्यानां परिणामवादः स इतरत्र बहुत्र अस्मान् उपकरोति। न केवलम् अयम् एकः परिणामवादः, बहुषु अंशेषु यः त्रैगुण्यवादः, सर्वेपि जगति दृश्यमानाः विकाराः, अर्थादृश्यमानानि कार्याणि गुणानामेव परिणामभूतानि। एवम् अनेकत्र साङ्ख्ययोगसिद्धान्तानाम् आवश्यकता वर्तते। तस्मादिदं द्वयम् अस्मिन्नपि काले श्रद्धया अध्येतव्यम्, अध्यापनीयञ्च। अस्तु, एतावता अयं कश्चन विषयः यथामति समयस्य सीमाम् अनुसृत्य अयं विषयः निरूपितः। संस्कृतशौर्यम् इति फेस्बुक् गणे व्याख्यानं कर्तव्यमिति राजकुमारेण यथा निर्दिष्टं तथैव व्याख्यानं कृतं वर्तते। भवद्भ्यः यावन्तः ये वा देशस्य विश्वस्य वा विविधेषु कोणेषु स्थित्वा भवन्तः श्रुतवन्तः सन्ति, भवद्भ्यः सर्वेभ्योऽपि धन्यवादाः। एवमेव व्याख्यानं